उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं महाविष्णुम् ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् मृत्योर्मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुम् उग्रं वीरं
वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमम्यहं मृत्योर्मृत्युं नमम्यहम् उग्रं वीरं महाविष्णुं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्व
सर्वतोमुखम् ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रम् नृसिंहं भीषणं भद्रम् मृत्योर्मृत्युं नमम्यहम् मृत्योर्मृत्युं नमम्यहम्